ओम श्री गणेशाय नमः। ओम श्री गुरुभ्यो नमः। ओम श्री मात्रे नमः। श्री देव्य अथर्वशीर्षम्। ओम भद्रं कर्णे भिश्रुणुयाम देवाः, भद्रं पश्ये माक्षभिर्यजत्राः, स्थिरैरंगैस्तुष्टुवागं सस्तनूभिः, व्यसेम देवहितं यदायुः। स्वस्ति न इंद्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांतिः। ओम सर्वे वै देवा देवी मुपतस्थुः, काशी त्वं महादेवीति सा ब्रवीत्। अहं ब्रह्मस्वरूपिणी, मत्तः प्रकृतिपुरुषात्मकं जगत्, शून्यं च शून्यं च। अहम् आनन्दानानन्दौ, अहं विज्ञानाविज्ञाने, अहं ब्रह्मा ब्रह्मणि वेदितव्ये, अहं पञ्चभूतान्यपञ्चभूतानि, अहमखिलं जगत्। वेदोऽहमवेदोऽहं, विद्याहमविद्याहम्, अजाहमनजाहम्, अथश्चोर्ध्वं च तिर्यक्चाहम्। अहं रुद्रेभिर्वसुभिश्चरामि, अहमादित्यैरुतविश्वदेवैः, अहं मित्रावरुणावुभौ बिभर्मि, अहमिन्द्राग्नि, अहमश्विनावुभौ। अहं सोमं त्वष्टारं भूषणं भगं दधामि, अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि, अहं दधामि द्रविणं हविष्मते, सुप्राव्ये यजमानाय सुन्वते, अहं राष्ट्री संगमनि वसूनां चिकितुषी प्रथमा यज्ञियानां, अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे। य एवं वेदा स दैवीं संपदमाप्नोति, ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां, तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां, दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाशयित्र्यै ते नमः। देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति, सा नो मन्द्रेशमूर्जं दुहानाधेनुर्वागस्मानुपसुष्टुतैतु। कालरात्रीं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं, सरस्वतीमदितिं दक्षदुहितरं नमामः पावनां शिवाम्। महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि, तन्नो देवी प्रचोदयात्। अदितिर्ह्यजनिष्ठ दक्षया दुहिता तव, तां देवा अन्वजायन्त भद्रा अमृतबन्धवः। कामो योनिः कमला वज्रपाणिर्गुहाहसा, मातरिश्वाभ्रमिन्द्रः पुनर्गुहासकला, मायया च पूरुच्यैषा विश्वमातादिविद्योम्। एषा आत्मशक्तिः, एषा विश्वमोहिनी, पाशाङ्कुशधनुर्बाणधरा, एषा श्रीमहाविद्या। य एवं वेदा स शोकं तरति, नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः। सैषा वैष्णव्यष्टौ वसवः, सैषैकादश रुद्राः, सैषा द्वादशादित्याः, सैषा विश्वे देवाः सोमपा असोमपाश्च, सैषा यातुधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः, सैषा सत्त्वरजस्तमांसि, सैषा ब्रह्मविष्णुरुद्ररूपिणी, सैषा प्रजापति इन्द्रमनवः, सैषा ग्रहनक्षत्रज्योतींषि
कला काष्ठादि कालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं भुक्ति मुक्ति प्रदायिनीं अनंतां विजयां शुद्धां शरण्यां शिवदां शिवाम् वियदीकारसंयुक्तं वीतिहोत्रसमन्वितं अर्धेन्दुलसितं देव्या बीजं सर्वार्धसाधकं एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वामश्रोत्रबिन्दुसंयुक्तष्टातृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्छेन वार्णकोर्णः स्यान् महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभाम् पाशांकुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुघां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्यास्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्ष्या जैका नैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् इदम् अथर्वशीर्षं योधीते स पञ्चाथर्वशीर्षफलमाप्नोति इदम् अथर्वशीर्षमज्ञात्वा योर्चां स्थापयति सतलक्षं प्रजप्त्वापि सोर्चा सिद्धिं न विन्दति शतम् अष्टोत्तरं चास्य पुरश्चर्या विधिस्मृतः दशवारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते महादुर्गाणि तरति महादेव्याः प्रसादतः सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीयः सन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवतासान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेदा इत्युपनिषत् स्वस्ति प्रजाभ्यां परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु. Thank you for watching my video. Please subscribe to my YouTube channel Sharanagati, your channel for learning Sanskrit slokas.